श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तडितराणि तृणाय मेने स्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। ओम अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषापद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो न तजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यंस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे तृतीये साधनाध्याये तृतीयः गुणोपसंहारपाठः। तत्र द्वितीयम् अधिकरणं सर्ववेदान्तप्रत्ययाधिकरणानन्तरिकम् अन्यथात्वाधिकरणम्। यथा सर्ववेदान्तेषु उपपादितं दहरादिकम् एकमेव भिन्नं नास्ति, तत्र ऐक्यम् इत्युपपादितम्। इदानीं तद्वदेव तर्हि उद्गीतविद्यायाः छान्दोग्ये वाजसने ये च प्रतिपादितयोः द्वयोः अपि एकत्वम् उत भिन्नत्वम् इत्येवं रूपेण पुनः संशये सति तत्र तु उद्गीतविद्ययोः नानात्वमेव इति साधयति। अन्यथात्वं तत्र उद्गीतविद्या तु भिन्ना, तत्कथं तदुपपादयति अस्मिन् अधिकरणे। अन्यथात्वं शब्दादिचेन्नाविशेषात् न वा प्रकरणभेदात् परोवरीयस्त्वादिवत् संज्ञातश्चेत्तदुक्तम् अस्ति तु तदपि व्याप्तेश्च समञ्जसम् इति सूत्रचतुष्टयात्मकम् इदम् अन्यथात्वाधिकरणम्। ततत्र आदौ अस्य अधिकरणस्य पारायणम्। अन्यथात्वं शब्दादिचेन्नाविशेषात् अस्ति तु उद्गीतविद्या वाजिनां छन्दोगानाञ्च। वाजिनां तावत् हन्तासुरान् यज्ञ उद्गीथेनात्ययामा इत्यारभ्य उद्गीथे प्राणदृष्ट्या उपासनं शत्रुपरिभवफलं विहितम्। छन्दोगानामपि तद्धदेवा उद्गीतमाजह्रुः अनेन येनमभिहनिष्यामः इत्यारभ्य उद्गीते प्राणदृष्ट्या उपासनमेव शत्रुपरिभवफलमुक्तम्। किमुभयत्र विद्यैक्यम् उत विद्याभेदः इति संशयः। चोदनाद्यविशेषात् विद्यैक्यम् इति पूर्वः पक्षः। राद्धान्तस्तु यद्यपि उभयत्र उद्गीते प्राणदृष्ट्या उपासनम् अविशिष्टं मुक्तं, तथापि छन्दोगानाम् ओमित्येतदक्षरमुद्गीतमुपासीता इति प्रकृत्या उद्गीतमाजह्रुः अनेन अभिहनिष्यामः इति उद्गीतावयवे प्रणवे प्राणदृष्ट्या उपासनमुक्तम्। वाजिनां तु हन्तासुरान् यज्ञ उद्गीथेनात्ययामा इत्युपक्रमात् अविशेषेण कृत्स्नोद्गीथे प्राणदृष्ट्या उपासनमुक्तं। कृत्स्नोद्गीथे प्राणदृष्ट्या उपासनमुक्तम्। अथः य एवायं मुख्यः प्राणः तमुद्गीतमुपासाञ्चक्रिरे इति छन्दोगानाम् उद्गानकर्मणि उद्गीत अवयवे प्रणवे प्राणदृष्टिविधानात्। वाजिनां तु अथ हेमसामान्यं हेममासन्यं प्राणमूचुः त्वमुद्गाय इति तथेति तेभ्य एष प्राण उद्गायत् इति
कृत्स्नोद्गीतस्य कर्तरि प्राणदृष्टिविधानाच्च उभयत्र रूपभेदाद्विद्याभेदः इति सूत्रार्थस्तु अन्यथा त्वं शब्दादिज्ये इति चेत् राद्धां तच्छायया परिचोद्य न अविशेषात् इति पूर्वपक्षी परिहरति। अथ य एवायं मुख्यप्राणः तमुद्गीतमुपासाञ्चक्रिरे। अथ य एवायं मुख्यप्राणस्तमुद्गीतमुपासाञ्चक्रिरे। अथ हेममासन्यं प्राणमूचुः त्वन्न उद्गाय इति तथेति तेभ्य एष प्राण उदगायत् इति एकत्र उद्गीते प्राणदृष्टिशब्दात् इतरत्र उद्गातरि प्राणदृष्टिशब्दाच्च रूपान्यथा त्वमिति चेत् न रूपभेदः कुतः अविशेषात् उपक्रमे हि अविशेषेण उद्गीथेनात्ययाम उद्गीथमाजह्रुः अनेनैनमभिहनिष्यामः इति उद्गीथस्यैव उपास्यत्वप्रतीतेः त्वन्न उद्गाय इति तथेति तेभ्य एष प्राण उदगायत् इति कर्मण्येव उद्गीथे कर्तृत्वम् उपचर्यते। कर्मण्येव उद्गीथे कर्तृत्वमुपचर्यते इति युक्तम्। अन्यथा उपक्रमविरोधः स्यात्। न वा प्रकरणभेदात् परोवरीयस्त्वादिवत् न चैतदस्ति यद्रूपैक्याद्विद्यैक्यमिति। कुतः प्रकरणभेदात् छान्दोग्ये हि छान्दोग्ये हि ओमित्येतदक्षरमुद्गीतमुपासीता इति उद्गीतावयवभूतं प्रणवम् उपास्यं प्रकृत्य उद्गीतमाजह्रुः इति वचनात् उद्गीतावयवभूतः प्रणव एव उद्गीतशब्देनोच्यते इति गम्यते। वाजसनेयके तु अविशेषेण उद्गीथेनात्ययाम इत्युपक्रमात् कृत्स्नोद्गीतः उपास्यः प्रकृतः। अथ उद्गीथे प्राणदृष्ट्यविशेषेऽपि रूपभेदाद्विद्याभेदः परोवरीयस्त्वादिवत् यथा एकस्यामपि शाखायाम् उद्गीतावयवभूते प्रणवे परमात्मदृष्टिविधानसाम्येऽपि हिरण्मयपुरुषदृष्टिविधानात् परोवरीयस्त्वादिगुणविशिष्टदृष्टिविधानम् अर्थान्तरमिति रूपभेदः तद्वदत्रापि। एवं प्रकरणभेदेन उपक्रमः एव एकत्र उद्गीतावयवविषयत्वेन अन्यत्र कृत्स्नोद्गीतविषयत्वेन उपासनभेदे सिद्धे सति उपसंहारस्थं कर्मविषयं कर्तृविषयं च प्राणदृष्टिविधानं यथाश्रुतम् अवतिष्ठत इत्यभिप्रायः। संज्ञातश्चेत् तदुक्तमिति तु संज्ञातश्चेत्तदुक्तमस्ति तु तदपि उद्गीतविद्या इति संज्ञैक्यात् तद्विधेयैक्यमुक्तं चेत् तत् संज्ञैक्यं विधेयभेदेऽपि अस्त्येवेत्यर्थः। यथा नित्याग्निहोत्रे कुण्डपायिनाम् अयनाग्निहोत्रे च यथा च छान्दोग्ये प्रथमप्रपाठकोदितासु बह्वीषु विद्यासु उद्गीतविद्या इति संज्ञैक्यम् व्याप्तेश्च समञ्जसम्। प्रथमप्रपाठके उपक्रमवत् उत्तरास्वपि उद्गीतविद्यासु उद्गीतावयवस्य प्रणवस्यैव उपास्यत्वव्याप्तेः मध्यगतस्य तद्धदेव उद्गीतमाजह्रुः इति उद्गीतशब्दस्यापि प्रणवविषयत्वमेव समञ्जसम् इति
अन्यथात्वाधिकरणं। श्रीमते रामानुजाय नमः। पूर्वतन सर्ववेदान्तप्रत्ययाधिकरणे तत्र फलसंयोगः एवञ्च किमस्ति तत्र फलसंयोगः समानः वर्तते। अतः चोदनादिसंयोगः अपि चोदनादित्वं प्रेरकवाक्यत्वं विधिवाक्यत्वं च समानं वर्तते। अतः एका एव विद्या इत्युक्तं वैश्वानरविद्यायाम् एवञ्च दहरविद्यायां च। एतादृशक्रमेण पश्यामः चेत् उद्गीतविद्या एकत्र छान्दोग्ये सामवेदीय उपनिषदि उपपादिता, अपरत्र बृहदारण्यके वाजसेनैक उपनिषदि अपि प्रतिपादिता। वाजसेनैके इति उक्तत्वात् तत्र बृहदारण्यके शाखाद्वये अपि, नाम माध्यन्दिनशाखायाम् एवं काण्वशाखायां च उभयत्रापि बृहदारण्यके तत्तादृश उद्गीतविद्यायाः प्रक्रमः वर्तते। परन्तु उभयत्र उद्गीतविद्या इति उद्गीतशब्देन उपपादनमस्ति चेदपि फलसंयोगः अपि एकप्रकारः, एवञ्च तत्र उपपादनक्रमे विधिः अपि समाना एव। चोदनापि अविशिष्टा, फलसंयोगोऽपि अविशिष्टः, समानः। अतः उद्गीतविद्यायामपि तत्र ऐक्यम् एकत्वमेव। तत्रोक्ता उद्गीतविद्या नाम छान्दोग्ये प्रोक्ता उद्गीतविद्या, एवमेव बृहदारण्यके वाजसनेयके उपपादिता उद्गीतविद्या इति उभयोः उद्गीतविद्ययोः समानत्वमेव ऐक्यमेव इति पूर्वतन सर्ववेदान्तप्रत्यये उक्तक्रमरीत्या तु ऐक्यप्रकारः एव आयाति। परन्तु तयोः द्वयोः मध्ये रूपे भेदः वर्तते। रूपभेदात् विद्याभेदः अस्ति। तत्तादृशविद्याभेदः अस्माभिः साधनीयः। तदर्थम् इदं नूतनम् अधिकरणम्, एतत् अन्यथात्वाधिकरणम्। तत्तु उद्गीतविद्यायाम् अन्यथात्वमेव भेद एव उपपादयति। कथमिति आलोकयामः। अस्ति हि उद्गीतविद्या वादिनां छन्दोगानां च। वाजिनां संहितायाम् इति चेत् तत्र वाजिमाद्यन्दिनशाखायाम् इत्यर्थः, एवञ्च वाजी काण्वशाखायाम् इत्यर्थः। वाजसनेयक उपनिषदि नाम बृहदारण्यके किमिति वाजिनां तावत् हन्तासुरान् यज्ञ उद्गीथेन अत्ययाम। यज्ञे असुरान् उद्गीथेन अत्ययाम। उद्गीथेनैव पूर्णरूपेण अत्ययाम चेत् नाशयामः। हन्ता इत्युक्तत्वात् खलु प्रसिद्धौ, नाम अत्ययाम खलु, नाशयामः एव खलु। उद्गीथेनैव नाशो भवितुमर्हति। अतः अन्यः प्रयत्नः एव नापेक्षितः। उद्गीथोपासनं भवति चेत् शत्रूणाम् असुराणां राक्षसस्वभावानां तेषां विनाशो भवति इत्यारभ्य तत्र उद्गीथे प्राणदृष्ट्या तर्हि केन कीदृश उपासनं क्रियते चेत् शत्रुपरिभवः उद्गीतविद्यायां भवति, नाम प्रणवोपासने भवति। यत् प्रणवोपासने
प्राणदृष्ट्या उपासनं भवति चेत् प्रणवोऽयं प्राणः इति प्रणवे प्राणदृष्ट्या उपासनं भवति चेत् तदुपासनेन शत्रुपराजयः भवति, शत्रुविनाशः भवति इति शत्रुपरिभवफलकम् इदं प्राणदृष्ट्या उपासनं प्रणवोपासनं नाम उद्गीथोपासनम् इति तत्र बृहदारण्यकोपनिषदि स्पष्टरूपेण उपपादितम्। नाम उद्गीथे प्राणदृष्टिः कार्या, येन शत्रुपरिभवः भवति, राक्षसानां विनाशो भवति। तेनैव विनाशो भवति चेत् अन्यान्य आयुधादीनाम् उपादाय तद्वारा शत्रुपरिजयार्थं पराजयार्थं तत्र अन्यजीवहिंसादिकं तत्तादृशं न कर्तव्यम्। अतः तेनैव भवति खलु इति प्रसिद्ध्यर्थे उपपादनं करोति। एवमेव छान्दोग्योपनिषदि अपि समानं प्रकरणमिव भाति, तत्रापि एवमेव उपपादनं भवति। छन्दोगानामपि तद्धदेवा उद्गीथमाचह्रुः अनेन एनमभिहनिष्यामः। अत्रापि हा इति प्रसिद्धौ। तदेव अस्ति खलु। देवाः आजह्रुः, किमाजह्रुः? उद्गीथमाजह्रुः। समन्तात् जह्रुः, परिपूर्णरूपेण उद्गीथस्य तत्तादृशं गानं ते अकुर्वन्। अनेनैव एनान् अभिहनिष्यामः। एनान् नाम शत्रून् परिपूर्णरूपेण हननं कर्तुं शक्नुमः। अत एव देवाः अपि शङ्खध्वानादिना अपि शत्रुपराभवं कुर्वन्ति। अत एव युद्धस्य आरम्भेऽपि शङ्खध्वानं कुर्वन्ति। तच्छङ्खध्वानेनैव प्रायः ते शत्रवः हताः एव भवन्ति। अस्मास्वपि अन्तरङ्गशत्रवः केचन भवन्ति, कामक्रोधलोभमोह मद मूर्च्छादयः इत्यादयः। तेषामपि हननम् अस्माभिः कर्तव्यं। तदर्थमेव तत्र मन्दिरादिषु बहिः गृहे अन्यत्र च सर्वत्रापि शङ्खध्मानप्रक्रिया, शङ्खध्मानेनैव प्रणवस्य अनुसन्धानम् उच्चैः कुर्वन्तः उपासनं कुर्वन्ति। तेनैव शत्रुपराजयः भवति। शत्रूणां पराजयः इति कृत्वा तत्र जीवहिंसा एवञ्च शत्रूणां रक्तपातादिद्वारा भवति इत्येवं रूपेण नार्थः। परितः शत्रवः शत्रुषु दुर्भावः भवति चेत् तत्तादृशः दुर्भावहननेनापि शत्रुपराजयः भवति। अतः तत्तादृशं शत्रुपराभवादिकं जयादिकं नाशादिकं एतत् प्रणवद्वारा उद्गीथद्वारा उच्चैः गानद्वारा भवति। अतः यज्ञशालायामपि तत्तादृशस्य उद्गीतस्य उद्गानं कर्तुमेव तत्र अग्निरक्षकः अग्निध्रः भवति। सः प्रणवेनैव ओङ्कारस्य उच्चारणेनैव तत्तादृशं कार्यं करोति। अन्येपि बहवः उद्गीथेन फलादिकं वर्तते। तन्मध्ये इदमेकं फलं यत्र च प्राणदृष्ट्या उपासनं विहितं शत्रुपराजयार्थम्। तदत्र छान्दोग्योपनिषदि अपि अनेनैव अभिहनिष्यामः इत्यारभ्य उद्गीथे प्राणदृष्ट्या उपासनमेव शत्रुपरिभवफलम् उक्तम्। शत्रुपरिभवस्य कृते प्राणदृष्ट्या उपासनमेव प्रोक्तम्। एवञ्च प्राणदृष्ट्या उपासने कृते शत्रुपरिभवः फलम्। तत्रापि प्राणदृष्ट्या उपासने कृते शत्रुपरिभवः फलम् इत्येव प्रतिपादितं बृहदारण्यकोपनिषदि अपि। अतः
उभयत्रापि प्रेरणापि समाना चोदनापि समाना एवञ्च फलसंयोगः अपि समानः। प्राणदृष्ट्या उपासने कृते शत्रुपरिभवरूपं फलं प्राप्नोति। एवञ्च पूर्वोक्तन्यायेन चोदनाद्यविशेषः एवञ्च फलसंयोगः उभयमपि समानरूपेण अस्ति चेत् अनयोः द्वयोः अपि विद्यैक्यम्। अतः छान्दोग्ये प्रोक्ता दहरविद्या उद्गीतविद्या एवञ्च बृहदारण्यके उपनिषदि उपपादिता उद्गीतविद्या समाना एव इति अनयोः द्वयोः विद्यैक्यमेव खलु इति पूर्वपक्षिणाम् आशयः। किम् उभयत्र विद्यैक्यम् उत विद्याभेदः इति संशयः। चोदनाद्यविशेषात् विद्यैक्यमिति पूर्वपक्षः। चोदनादि प्रेरणादि अविशेषात् तत्रापि विधिः अत्रापि विधिः, तत्रापि फलम् अत्रापि फलम्, फलमपि उभयं समानं शत्रुपरिभवः। उपासने विधानमपि प्रोक्तं। किं विधानम् इति चेत् प्राणदृष्ट्या विधानम्। अतः प्राणदृष्ट्या विधानस्यापि समानत्वात् विधिसमानं चोदनादिसमानं प्रेरणा च समाना एवञ्च तत्र फलसंयोगः अपि समानः। अतः विद्यैक्यम् इति पूर्वः पक्षः इति प्रबले पूर्वपक्षे पुनरपि आपन्ने सति उक्ते वदति राद्धान्तस्तु सत्यम् उभयत्रापि प्राणदृष्ट्या उपासनं वर्तते, अविशिष्टमेव वर्तते। यद्यपि उभयत्र उद्गीते प्राणदृष्ट्या विषय उपासनं विहितं प्रेरितम्, उभयत्रापि प्राणदृष्ट्या उपासनार्थं प्रेरणा वर्तते, तदुक्तम् अविशिष्टं तत्। तथापि एतदेकमुक्तं तत् तेन सह फलसंयोगः अपि समानः, तदपि अस्माभिः उपलक्षणविधेया गृहीतुं शक्यते, यथा पूर्वतन अधिकरणे उपपादितमासीत्। सत्यम् अविशिष्टं तथापि छन्दोगानाम् ओमित्येतदक्षरमुद्गीतमुपासीता इति प्रकृत्य उद्गीतमाजह्रुः अनेन एनान् अभिहनिष्यामः इति उद्गीतावयवे प्रणवे प्राणदृष्ट्या उपासनम्। तत्र उद्गीतम् इत्यस्ति एकत्र ओम् इत्येवं रूपेण प्रणवः एव वर्तते। आलोचनीयम्, उद्गीतम् इति चेत् साक्षात् प्रणवः इत्येवं रूपेण वयं चिन्तयामः, एवं नास्ति। उद्गीते प्रणवः एकः अंशः। प्रणवस्य उद्गानं क्रियते चेत् तदानीं तदुद्गीतं भवति, अन्यथा तदुद्गीतं भवति इति नास्तः। अन्यान्यस्यापि बीजाक्षरस्य उद्गानादिकं कर्तुं शक्यते, तदपि उद्गीतं भवति। विभिन्नप्रकारेण उद्गीतविद्या तु तत्र तत्र अभीता एव शास्त्रे। अतः उभयोर्मध्ये कश्चन रूपे भेदः वर्तते। अत्र छान्दोग्योपनिषदि उद्गीतम् उपासीता इति नोक्तम्, ओमित्येतदक्षरम् उपासीता इत्युक्तं, यच्च अक्षरम् उद्गीतस्य एकः अवयवः अंशः। परन्तु बृहदारण्यकोपनिषदि उद्गीतमेव प्राणदृष्ट्या उपासीता इत्येवं रूपेण उपपादितं। नाम प्रणवस्यैव यत् उद्गानं भवति पूर्णरूपेण सार्धत्रिमात्रकत्वेन रूपेण, तस्य उद्गीतस्य तत्र उपासनं विहितम्। तद् ओमित्यक्षरम् उपासीता उद्गीतमुपासीता, तदपि समीचीनं प्राणदृष्ट्या उपासीता उभयत्रापि। परन्तु अत्र उद्गीतमाजह्रुः अनेन येनमाभिहनिष्यामः, अनेन एनान् शत्रून् अभिहनिष्यामः इति उद्गीत अवयवे प्रणवे प्राणदृष्ट्या उपासनं प्रोक्तम्।
वाजिनान्तु हन्तासुरान् यज्ञे उद्गीथेन अत्ययाम। वाजिनामिति चेत् बृहदारण्यकोपनिषदि तत्र उपक्रमः असुरान् यज्ञे उद्गीथेन अत्ययाम इति अविशेषेण कृत्स्नोद्गीथे प्राणदृष्ट्या उपासनं संपूर्णे उद्गीथे एव नाम प्रणवसहित उद्गानं यद्वर्तते तेनैव तत्र उपासनं विहितं प्राणदृष्ट्या उपासनं विहितं तेन शत्रूणां परिभवः फलं शत्रुपरिभवोऽपि फलं परन्तु तत्र प्रणवस्य उपासनं प्रोक्तम् अत्र तु उद्गीतस्यैव सम्पूर्णस्य उपासनं प्रोक्तं प्राणदृष्ट्या उपासनं प्रोक्तम् इति रूपे भेदः वर्तते। तत् कथं स्पष्टं भवति इति चेत् पुनः दर्शयति। अथः य एवायं मुख्यप्राणः प्राणदृष्ट्या इत्यस्ति मुख्यप्राणः इति तम् उद्गीतमुपासाञ्चक्रिरे। अथ एवायं मुख्यप्राणः तमुद्गीतमुपासाञ्चक्रिरे इति छन्दोगानाम् उद्गानकर्मणि उद्गीत अवयवे प्रणवे प्राणदृष्टिविधानात्। आरम्भस्तु अस्ति अत एवायं मुख्यप्राणः तमुद्गीतमुपासाञ्चक्रिरे परन्तु शत्रुपरिजयार्थम् ओमित्येतदक्षरमुद्गीतमुपासीत उद्गीतमाजह्रुः अनेन एनमभिहरिष्यामः इति उद्गीत अवयवे प्रणवे प्राणदृष्टिः उपपादिता। अतः स्पष्टयन्ति छन्दोगानाम् उद्गानकर्मणि उद्गीत अवयवे प्रणवे प्राणदृष्टिविधानात्। वाजिनान्तु कुत्र अस्ति तत् आरम्भे एव एवं रूपेण वर्तते। वाजिनान्तु अथ हेममासन्यं प्राणमूचुः अतः इमम् आसन्यम् आसन्यम् इति चेत् अतिसमीपस्थम् इत्यर्थः। आसन्यम् इममेव आसन्यम् अतिसमीपस्थं प्राणम् ऊचुः त्वम् उद्गाय इति तथेति तेभ्यः एषः प्राणः उदगायत्। त्वम् उद्गाय इत्येवं रूपेण उपपादनम् अकरोत् प्रेरणाम् अकरोत्। अस्तु तथा इति तथैव भवतु तेभ्यः एव उदगायते इति कृत्स्नोद्गीतस्य कर्तरि प्राणदृष्टिविधानाच्च हे प्रणव हे उद्गीत त्वमुद्गाय इत्येवं रूपेण उक्त्वा प्राणमेव ऊचुः त्वमुद्गाय इति तदानीं कृत्स्न उद्गीतम् उद्गाने एव उपासाञ्चक्रिरे उदगायते प्राणाः उद्गानमकुर्वन् नाम अत्र पूर्णरूपेण कृत्स्न उद्गीतकर्तरि एव उद्गानं यः करोति प्रणवस्य तत्तादृशे एव प्राणदृष्टिः विहिता। तत्र तु केवलं प्रणवे एव प्राणदृष्टिः उपपादिता यश्च प्रणवः उद्गीतस्य एकः अवयवः अंशः इति। अतः उभयत्रापि प्राणदृष्टिविधानमपि वर्तते तथापि रूपे भेदः अस्ति। प्राणदृष्टिविधानं तत्र प्रणवे अत्र तु प्राणदृष्टिविधानम् उद्गीते सम्पूर्णे कृत्स्ने इत्यर्थः इति। अतः रूपभेदाद् विद्याभेदः। अन्यथा त्वं शब्दादिति चेत् इति राद्धां तच्छायया परिचोद्य यद् शब्दात् अन्यथात्वं वर्तते इति परिचोद्य पूर्वपक्षदृष्ट्या उत्तरं ददाति। किमिति न अविशेषात् उभयम् एकं। किम् अविशेषात् चेत् अविशिष्टत्वं तत्र फलसंयोगः एवञ्च चोदनादि
समानं प्रेरणा च समाना विधिः समाना इति पूर्वपक्षी तद्वदति। अन्यथा त्वं शब्दात् कीदृशशब्दः इति चेत् तत्र प्रणवोपासनं वर्तते, अत्र तु सम्पूर्ण उद्गीतस्यैव उपासनं वर्तते इति भेदो अस्ति खलु शब्देन इति सिद्धराद्धान्तदृष्ट्या राद्धान्तछायया आक्षेपः, पूर्वपक्षदृष्ट्या तस्य प्रत्युत्तरं नास्ति। उभयत्रापि फलसंयोगः चोदनाद्यविशेषस्य विद्यमानत्वात् विद्यैक्यमेव इति पूर्वपक्षिणाम् अभिप्रायेण इदं सूत्रम् इत्यर्थः। परन्तु सिद्धान्तदृष्ट्या तु अत्र रूपभेदात् विद्याभेदः अस्त्येव इति। अथः य एवायं मुख्यप्राणः तमुद्गीतमुपासाञ्चक्रिरे अथ हेममासन्यं प्राणमूचुः त्वं न उद्गाय इति तथेति तेभ्य एष प्राण उदगायत्। उभयमपि पश्यति, उभयमपि वाक्यं पूर्वमपि अस्माभिः आलोकितम्। एकं छान्दोग्यस्य वाक्यम्, अपरं बृहदारण्यकोस्य उपनिषदः वाक्यम्। एकत्र उद्गीते प्राणदृष्टिशब्दात्, इतरत्र उद्गातरि प्राणदृष्टिशब्दात्। एकत्र उद्गीते प्राणदृष्टिः उद्गानम्, अपरे उद्गानस्य कर्ता अस्ति खलु प्रणवः। प्राणऊचुः तत्र उद्गानस्य कर्ता, उद्गानस्य अंशरूपेण विद्यमानः प्रणवः एव। अतः उद्गानस्य कर्तरि प्रणवे प्राणदृष्टिः इति विद्यमानत्वात् रूप अन्यथात्वम् अस्त्येव खलु, रूपभेदः अपि नास्ति खलु, रूपं समानमेव। किमस्ति अत्र? उद्गीते प्राणदृष्टिः, प्रणवे प्राणदृष्टिः। उद्गीतं कस्य भवति? उद्गानं प्रणवस्यैव भवति। एवञ्च उद्गानस्य कृते कर्ता प्रणवः एव साक्षात्। अतः उद्गानकर्तरि एव तत्र उपासनस्य, प्राणदृष्ट्या उपासनस्य उपपादनात् विधानात् रूपमपि समानमेव खलु। अंशः इत्येवं रूपेण भवन्तः उपपादयन्ति, परन्तु सः अंशभूतः प्रणवः कः? उद्गानस्य कर्ता एव। कस्य उद्गानं? प्रणवस्यैव उद्गानं। नाम त्वं प्राण ऊचुः इत्येवं रूपेणैव खलु तद्वदति। अतः उद्गानस्य कर्तरि प्रणवे एव पुनः उपासनमिति विद्यमानत्वात् उभयं रूपमपि समानमेव खलु इति आक्षेपः। प्रणव उभयोः द्वयोः रूपसामान्यात् रूप अन्यथात्वम् अस्त्येव इति चेत् न रूपभेदः, न रूपभेदः कुतः? अविशेषात्। पश्यन्तु, अभिन्नत्वात्। उपक्रमे अविशेषेण उद्गीतेन अत्ययामा इत्युक्तम्। उपक्रमे अविशेषेण उद्गीतेन अत्ययामा इत्येवं रूपेण प्रोक्तं छान्दोग्योपनिषदि, बृहदारण्यकोपनिषदि। छान्दोग्ये उद्गीतमाजह्रुः अनेन एनमभिहनिष्यामः इत्येवं रूपेण प्रोक्तम् इति उद्गीतस्यैव उपास्यत्वेन प्रतीतेः त्वन्न उद्गाय इति तथेति तेभ्येष प्राण उद्गायत् इति कर्मण्येव उद्गीते कर्तृत्वम् उपचर्यते इति युक्तम्। अत्र यद्यपि त्वन्न उद्गाय इत्युक्तं, त्वं न उद्गाय इत्युक्तं, तदानीं तेन प्रत्युत्तरम् उक्तं तथेति। अनन्तरं तेभ्यः एषः प्राणः उदगायत्, एषः प्राणः एव उद्गानम् अकरोत्।
नाम प्राणदृष्ट्या इत्युक्तं खलु प्राणः एव उद्गायति इत्यर्थः तदानीं उद्गाय इति कस्य त्वं न उद्गाय त्वम् उद्गानं मा कुरु इत्युक्तं तथेति इत्युक्तं तदानीं तु त्वन्न उद्गाय इति चेत् तव उद्गानं नापेक्षितम् इत्यभिप्रायः तर्हि कः उद्गानं करोति प्राणः वक्ति तेभ्यः एष प्राणः उदगायते त्वन्न उद्गाय इत्येवं रूपेण तत्कृते एव प्राणस्य कृते एव उपपादनं प्राणमेव उद्दिश्य उपपादयति अनन्तरं प्राणः एव तेभ्यः एषः प्राणः उदगायते एषः प्राणः एव उद्गानम् अकरोत् तदानीं प्राणानां वस्तुतः किमस्ति अन्तःशरीरे विद्यमानः मुख्यप्राणः यो वर्तते वायुविशेषः तदाधारेणैव प्रणवस्य उद्गानं भवितव्यम् उद्गानरहितः अपि प्रणवः वर्तते उद्गानसहितः अपि प्रणवः वर्तते अत्र तु केवलं प्रणवस्य उपासनं प्रोक्तम् अत्र तु उद्गानस्यैव प्राणदृष्ट्या उपासनं प्रोक्तम् अतः रूपभेदः अस्त्येव एतद्रूपभेदः कथं ज्ञायते इति चेत् उपक्रमादेव ज्ञायते यदि अत्र रूपभेदो नास्ति उभयमपि समानमेव इत्येवं रूपेण चिन्त्यते तर्हि उपक्रमस्य विरोधो भवति आरम्भे तु तत्र केवलं कस्य प्रणवस्यैव उपासनं प्रोक्तम् अत्र तु आरम्भादेव उद्गानस्यैव उपासनं प्रोक्तम् अतः यदि उभयम् एकम् इत्येवं रूपेण उच्यते तदानीं तु विद्याभेदः स्यात् इत्यभिप्रायः तदानीं तु उपक्रमविरोधः स्यात् इत्यभिप्रायः तदेव अत्र उपपादयति उद्गीतस्यैव उपास्यत्वप्रतीतेः त्वन्न उद्गाय इति तथेति तेभ्येष प्राण उदगायते इति कर्मण्येव उद्गीते कर्तृत्वम् उपचर्यते उपचारात् कर्मणि एव उद्गीते कर्तृत्वम् उपचर्यते इति उक्तम् अन्यथा उपक्रमविरोधः स्यात् कर्मण्येव उद्गीते यद्यपि उद्गानं करोतु इति तत् उद्गानं कस्य प्रणवस्य तदानीं प्रणवः इत्याकारकः कर्म भवति आब्जेक्ट् भवति परन्तु कर्मणि एव उद्गीते अत्र किमिति कर्तृत्वम् उपचर्यते उपचारः अन्यथा यदि एवं रूपेण नाङ्गीक्रियते तर्हि उपक्रमे प्रोक्तः अर्थः यो वर्तते सः अत्र विरुद्धो भवति यतोहि प्रणवमेव तमेव उद्गानमेव उद्गीतमेव उद्दिश्य अत्र उपपादनं क्रियते इत्यर्थः इति आदेशः दीयते अतः अन्यथा उपक्रमविरोधः स्यात् न वा प्रकरणभेदात् परोवरीयस्त्वादिवत् न चैतदस्ति यद्रूपैक्याद्विद्यैक्यमिति कुतः प्रकरणभेदात् पश्यन्तु रूपैक्यात् विद्यैक्यमित्येवं रूपेण भवता उच्यते उभयं रूपम् एकमेव अत्रापि प्रणवदृष्टिः अत्रापि उद्गीतस्यैव उपासनं यद्यपि उद्गीतम् इत्याकारकं तस्य अंशः एव अतः उद्गानं प्रणवः यस्य उपासनम् एवञ्च उद्गीतस्य उपासनम् उभयमपि रूपं समानमेव भिन्नं नास्ति इति यदि बलात् उच्यते तदानीमपि यत् रूपैक्यात् विद्यैक्यमिति कुतः प्रकरणभेदात् तत् नास्ति कुतः प्रकरणभेदात् प्रकरणम् उभयमपि भिन्नं कथं भिन्नं छान्दोग्ये उद्गीत अवयवभूतं प्रणवम् उपास्यं प्रकृत्य उद्गीतमाजह्रुः इत्युक्तम् उभयत्रापि रूपं भिन्नम् एकमेव इत्येवं रूपेण भवताम् अभिप्रायः पूर्वपक्षिणः आक्षेपसमये परन्तु एवं नास्ति उभयोः अपि रूपभेदः अस्ति न च रूपैक्यं न रूपैक्यं रूपैक्यमिव भाति परन्तु रूपैक्यं नास्ति कथं रूपैक्यं नास्ति रूपभेदो वर्तते यद् उपपादयति छान्दोग्ये सामवेदीय उपनिषदि ओमित्येतदक्षर उद्गीतमुपासीता इति स्पष्टरूपेण तस्य विधिः कृता
यत् ओम् इत्येतत् अक्षरम् इत्येवं रूपेणैव आरम्भः अस्ति। अक्षरमिति चेत् प्रणवः एव, सः उद्गीतस्य अवयवः एव। अग्रे उद्गीत अवयवभूतं प्रणवम् उपास्यम् उक्त्वा उद्गीतमाजह्रुः इति वचनात् उद्गीतमाजह्रुः इति वचनात् उद्गीत अवयवभूतः प्रणवः एव उद्गीतशब्देन उच्यते। अत्रापि उद्गीतमाजह्रुः इत्युक्तं चेत् सः उद्गीतशब्दः उद्गानपरः नास्ति, अपि तु प्रणवपरः एव। उद्गीतमाजह्रुः चेत् प्रणवमाजह्रुः इत्येव अर्थः, अन्यथा उपक्रमविरोधः भवति। आरम्भे तु प्रणवमुपासीता इत्येवं रूपेण उक्तत्वात् विधिः तत्रैव वर्तते इति विद्यमानत्वात् अग्रे उद्गीतमाजह्रुः इत्याकारकं वाक्यमपि प्रणवमाजह्रुः इत्येतस्मिन् अर्थे एव भवति। के प्रणवमाजह्रुः? देवाः एनमेव प्रणवम् इत्येवं रूपेण उपपादनं कुर्वन्ति। उद्गीत अवयवभूतः प्रणवः एव उद्गीतशब्देन उच्यते। वाजसनेयके तु अविशेषेण उद्गीतेन अत्ययाम। वाजसनेयके किमस्ति उपक्रमः? उद्गीतेन अत्ययाम इत्येवं रूपेणैव अस्ति, प्रणवेन अत्ययाम इति नास्ति। उद्गीतेन अत्ययाम इत्युक्तत्वात् पूर्णरूपेण उद्गीतेनैव शत्रुपरिभवः। अत्र तु प्रणवेन शत्रुपरिभवः प्रोक्तः, तत्र तु उद्गीतेन शत्रुपरिभवः प्रोक्तः इति उभयोर्मध्ये रूपे भेदः अस्ति। उद्गीतेन अत्ययाम इत्येव आरभ्य अग्रे शत्रुपरिभवार्थमपि उद्गीतस्यैव विधानं कृतम्। अतः सम्पूर्ण उद्गीतः एव तत्र शत्रुपरिभवफलकरूपेण विहितं वर्तते। अत्र तु प्रणवः एव केवलं शत्रुपरिभवफलकरूपेण विहितं वर्तते इति अनयोर्मध्ये रूपभेदः अस्त्येव। तर्हि आरम्भे एव तत्र प्रणवस्य उपासनं विहितम्, अत्र तु आरम्भे एव उद्गीतस्यैव उपासनं प्रोक्तम्। अग्रे अत्र कुत्रापि प्रणवशब्दः आगतः चेत् उत्कानमित्येव अर्थः वाजसनेयके। छान्दोग्ये अपि पुनः यत्र क्वापि अन्ये अग्रे पुनः उद्गीतशब्दः आगच्छति चेदपि सः उद्गीतशब्दः प्रणववाचकः एव भवेत्, अन्यथा उभयत्रापि उपक्रमः यो वर्तते तेन विरोधः भवति। अतः स्पष्टयन्ति अत्र वाचसनेयके तु उद्गीतेन अत्ययाम इत्युपक्रमात् कृत्स्नोद्गीतः उपास्यः इति प्रकृतः। अतः उद्गीते प्राणदृष्ट्यविशेषेपि उभयत्रापि उद्गीते प्राणदृष्टिरस्ति, तदविशिष्टं तदभिन्नम्। उभयत्रापि उद्गीते प्राणदृष्ट्यविशेषेपि रूपे भेदः अस्ति। तत्र तु प्राणे प्राणस्य प्रणवे प्राणदृष्ट्या उपासनम्, अत्र तु उद्गीतस्य उपासनम् इत्येवं रूपेण रूपे भेदः वर्तते एव इत्यर्थः। कर्मत्वं भिद्यते वा करणत्वं? प्राणदृष्टिः समाना, परन्तु तत्र प्रणवोपासनम्, अत्र तु उद्गीतोपासनं पूर्णरूपेण इत्यर्थः। उद्गीते अपि प्रणवः अंशो भवति, तत्रापि उद्गीतांश प्रणवोपासनमस्ति, अत्रापि प्रणवोपासनमस्ति, परन्तु उद्गीते पूर्णरूपेण प्रणवसहित उद्गाने उपासनं वर्तते, तत्र तु केवलप्रणवस्यैव उपासनं वर्तते। फलमपि उभयत्र समानं, शत्रुपरिभवः इति। तत्कथम् इति चेत् तत्कृते एकं दृष्टान्तं दर्शयति। परोवरीयस्त्वादिवत् इति, यथा एकस्यामपि शाखायाम् उद्गीतावयवभूते प्रणवे
परमात्मदृष्टिविधानसाम्येऽपि हिरण्मयपुरुषदृष्टिविधानात् विधानात् परोपरीयस्त्वादिगुणविशिष्टदृष्टिविधानम् अर्थान्तरमिति रूपभेदः तद्वत् उद्गीत अवयवभूते प्रणवे एव परमात्मदृष्टिः कार्या प्रणवे एव परमात्म अनुसन्धानं कर्तव्यम् एकत्र हिरण्यपुरुषदृष्टिविधानं क्रियते केवलम् एकत्र परमात्मविधानं परमात्मा अनुसन्धानं प्रणवे अपरत्र हिरण्यपुरुषविधानमपि क्रियते नाम हिरण्यपुरुषदृष्टिविधानमपि उच्यते तयोर्मध्ये भेदोऽस्ति कुतः तत्र केवलं परमात्मदृष्टिः अत्र तु गुणेन सहितस्य तस्य हिरण्यपुरुषस्य विधानम् इति परोवरीयस्त्वादि गुणदृष्टिविधानात् गुणविशिष्टदृष्टिविधानात् अर्थान्तरत्वम् एकत्र परमात्मदृष्टिविधानम् अपरत्र गुणविशिष्टपरमात्मदृष्टिविधानम् इति उभयत्रापि भेदः अस्त्येव प्रणवस्यैव उपासनम् अत्रापि प्रणवे एव परमात्मदृष्टिः अत्रापि प्रणवे एव परमात्मदृष्टिः परन्तु अत्र प्रणवे एव हिरण्यपुरुष इत्येवं रूपेण उक्तत्वात् गुणविशिष्टपरमात्मदृष्टिविधानम् इत्येवं रूपेण तत्र भेदोऽस्ति कथम् इति चेत् परमात्मनः विधानं यदस्ति तत् केवलपरमात्मदृष्टिविधानं यद्वर्तते तदपेक्षया वरीयः परः अतः परोवरीयः परत्वात् सः वरीयः भवति तद्विधानं वरीयं भवति इत्यर्थः इति श्रेष्ठं भवति इत्यर्थः उद्गीत एवमेव परोवरीयस्त्वादिगुणविशिष्टविधानम् अर्थान्तरमिति रूपभेदः यथा परोवरीयस्त्वे रूपभेदः अस्ति अर्थान्तरत्वेन रूपेण उच्यते तद्वत् अत्रापि प्रणवे दृष्टिः अत्र तु उद्गीते अनुसन्धानम् इत्येवं रूपेण उभयत्रापि भेदोऽस्त्येव इत्यर्थः इति एवं प्रकरणभेदेन उपक्रमे एव एकत्र उद्गीत अवयवविषयत्वेन अन्यत्र कृत्स्नोद्गीतविषयत्वेन प्रकरणभेदेन उपक्रमे एव एतत् प्रकरणं प्रणवोपासनप्रकरणम् एतत् प्रकरणम् उद्गीतोपासनप्रकरणं प्रणव अंगभूत उद्गीत अंगभूत प्रणवोपासनम् अंगसहित उद्गीतोपासनम् उद्गानोपासनम् इति उभयमपि भिन्नमेव भवति खलु अतः तत्प्रकरणं प्रणवप्रकरणम् एतत् प्रकरणम् उद्गीतप्रकरणम् इति भेदेन उपक्रमे एव एकत्र उद्गीत अवयवविषयत्वेन उद्गीतस्य अवयवभूत प्रणवः विषयः अन्यत्र कृत्स्नोद्गीतः विषयः इति उपासनभेदे सिद्धे उपासनभेदं मिथ्याकारकं सिद्धं भवति चेत् उपसंहारस्थं कर्मविषयं कर्तृविषयञ्च प्राणदृष्टिविधानं यथाश्रुतम् अवतिष्ठते अतः उपसंहारे यत् कर्मविषयं कर्तृविषयञ्च प्राणदृष्टिविधानं यथाश्रुतम् अवतिष्ठते इत्यर्थः तत्र कर्मविषयं प्रोक्तं चेदपि तदेव कर्तृरूपेणैव तत्र ग्रहणं कर्तव्यम् इति तु योग्यमेव उक्तं तत् पूर्वम् इति तत् यथाश्रुतमेव अवतिष्ठते तद् एकगुणमेव एकरीत्यैव भवति इत्यर्थः एवञ्च अत्र विद्याभेदः न एव ग्राह्यः विद्यैक्यं न अस्माभिः अनुसन्धेयम्
रूपभेदात् विद्याभेदः इत्यर्थः इति। परन्तु संज्ञा एका एव खलु। संज्ञातश्चेत् तदुक्तम् अस्ति तु तदपि। संज्ञापि एका अस्ति। उद्गीतविद्या इति संज्ञैक्यात् तद्विधेयैक्यमुक्तं चेत् संज्ञा तु तत्रापि उद्गीतविद्या अत्रापि उद्गीतविद्या इति एका एव अस्ति। एवञ्च उद्गीतविद्या इति संज्ञा तु बहुत्र वर्तते। विद्यान्तरेपि उद्गीतविद्या इत्येवं रूपेण अस्ति। यतः तत्र मध्ये मध्ये प्रणवः अनुसन्धानार्थम् आयाति। एवञ्च तत्र मध्ये मध्ये उद्गानम् आयाति। अतः उद्गानं यत्र आयाति तत्र सर्वत्रापि उद्गीतविद्या इति संज्ञा भवति इति कृत्वा वदामः चेत् अन्याः अपि बह्व्यः विद्याः उद्गीतविद्याः इत्येवं रूपेणैव स्युः। परन्तु संज्ञैक्यं वर्तते चेदपि विद्यैक्यं स्यादिति तु न नियमः। अतः उपपादयति यत् संज्ञैक्यम् ऐक्यात् विद्यैक्यम् उक्तं चेत् तत् संज्ञैक्यं विद्याभेदेपि अस्ति तु। विद्यायां भेदः अस्ति चेदपि संज्ञा तु एका भवितुमर्हति। तत्तु बहुत्र वर्तते। तद्दर्शयति अत्र अस्त्येवेत्यर्थः। यथा नित्याग्निहोत्रम् अपि अग्निहोत्रं भवति, कुण्डपायिनाम् ऐनमपि अग्निहोत्रं भवति। तर्हि कुण्डपायिनाम् ऐनम् अग्निहोत्रं यद्वर्तते तत् भिन्नम् अग्निहोत्रम्, एतत् भिन्नम् अग्निहोत्रं, परन्तु संज्ञा तु एका एव वर्तते। परन्तु तत्र कर्मणि भेदः अस्त्येव। कुण्डपायिनाम् ऐनरूप अग्निहोत्रं तु भिन्नमेव भवति इत्यर्थः इति। अतः दर्शयति नित्याग्निहोत्रे कुण्डपायिनाम् ऐनाग्निहोत्रे च यथा भेदः वर्तते तथा इत्यर्थः इति। नाम कर्मविशेष कुण्डपायिनाम् ऐनम् इति चेत् तत् कर्मविशेषाधिकारिणः तेषाम् अग्निहोत्रम्, एवञ्च नित्यम् अग्निहोत्रं कुर्वन्ति तेषाम् अग्निहोत्रम्, उभयमपि भिन्नं भिन्नम् इत्यर्थः इति। नाम अन्यम् उपासनं चलति, तदुपासनमध्येपि अग्निहोत्रं भवति, नित्यम् अग्निहोत्रं भवति, केवलाग्निहोत्रं, तदग्निहोत्रं तत्क्रमेणैव करोति। भिन्न अनुष्ठानमध्ये क्रियमाणम् अग्निहोत्रं तु तदनुगुणं भवति, तदग्निहोत्रं तु एतदपेक्षया भिन्नमेव भवति। यतोहि क्रमः भिन्नो भवति, तत्र अनुष्ठानाय अन्य अङ्गादिकमपि भिन्नं भिन्नं भवति। अतः कुण्डपायिनाम् ऐनाग्निहोत्रम् इत्याकारकं तु एतदपेक्षया यथा भिन्नम् इत्येवं रूपेण उच्यते। संज्ञा तु एका एव, अग्निहोत्रम् अग्निहोत्रम् इत्येव। अतः संज्ञैक्येन विद्यैक्यम् इत्येवं रूपेण न स्यात्। एवञ्चेत् कुण्डपायिनाम् अग्निहोत्रं नित्याग्निहोत्रम् उभयमपि समानं स्यात्, एवं तु न भवत्येव इत्यर्थः इति। यथा च छान्दोग्ये प्रथमप्रपाठके, छान्दोग्ये एव प्रथमप्रपाठके उदितासु बह्वीषु विद्यासु उद्गीतविद्या इत्येव संज्ञैक्यं। मध्ये मध्ये अन्यान्यविद्याः आयान्ति, तत्र सर्वत्रापि उद्गीतविद्या इत्येव संज्ञा अस्ति। तर्हि ताः अपि विद्याः किं उद्गीतविद्या एव वा न भवति। संज्ञा अस्ति इति कृत्वा तत्र विद्यैक्यम् इति न भवति। तत्र उपपादनं किमस्ति इति द्रष्टव्यं। रूपभेदादपि विद्याभेदः भवति। अतः तत्र रूपे भेदस्य विद्यमानत्वात् तत्र विद्या भिन्ना एव इत्यभिप्रायः। व्याप्तेश्च समञ्जसम्, अत्र तु अतः एव उक्तम्। अत्र विधिः अपि समाना अस्ति, फलसंयोगः अपि एकरीत्या एव वर्तते, प्राणदृष्ट्या एव उपासनं प्रोक्तं, तथापि अत्र विद्यायाः भेदः रूपभेदात्। अवयवभूतप्रणव उपासनम् अत्र अवयवीभूतप्रणवसहित उद्गीतस्य उपासनम् इति स्पष्टरूपेण अत्र उपपादितम्। उद्गीत अवयव प्रणव उपासनम् अत्र कृत्स्नोद्गीत उपासनम् इत्येवं रूपेण रूपभेदात् भेदः इत्यर्थः। अतः स्पष्टयति प्रथमप्रपाठके उपक्रमवत् उत्तरास्वपि उद्गीतविद्यासु
उद्गीत अवयवस्य प्रणवस्यैव उपास्यत्वप्राप्तेः मध्यगतस्य तद्धदेव उद्गीतमाजह्रुः इति उद्गीतशब्दस्यापि प्रणवविषयत्वमेव समञ्जसम्। उपक्रमः अस्ति प्रथमप्रपाठके उत्तरास्वपि उद्गीतविद्यासु उद्गीत अवयवस्य प्रणवस्यैव उपास्यत्वप्रतीतेः। तत्रापि अग्रेपि उपासनम् आदौ उपक्रमः प्रणवस्य, एवञ्चेत् अग्रेपि सर्वत्रापि उपासनं कस्य इति चेत् प्रणवस्यैव, तदेव योग्यम्, अन्यथा उपक्रमविरोधः भवति। अतः तस्यैव व्याप्तिः उपक्रमादारभ्य उपसंहारपर्यन्तमपि। अतः मध्ये कुत्रापि अन्यत् किमपि आयाति उद्गीतम् इत्येवं रूपेण, तदानीं तदपि उद्गीतं प्रणववाचकमेव स्यात्। अतः उपक्रम उपसंहार अनुकूलरूपेणैव मध्यगतः अर्थः अस्माभिः निर्णेतव्यः। एवञ्च छान्दोग्योपनिषदि उपक्रमे प्रणवोपासनं विहितम्, उपसंहारे प्रणवोपासनं परिपूर्णम् इत्येवं रूपेण प्रोक्तम्। अतः मध्ये कुत्रापि उद्गीतशब्दः आगतः चेदपि सः उद्गीतशब्दः प्रणवस्यैव वाचकः, नाम अंशस्यैव वाचकः, तदङ्गस्यैव वाचकः इत्यर्थः। अन्यथा उपक्रम उपसंहारविरोधः स्यात्। एवमेव वाजिनां संहितायाम् उद्गीतस्य उपासनम् आरब्धम्, उद्गीतस्यैव उपासनम् उपसंहृतं, मध्ये क्वापि प्रणवः आयाति चेदपि सः प्रणवः ओङ्कारः ओमिति शब्दः उद्गानस्यैव वाचको भवति इत्यर्थः, नाम कृत्स्नोद्गीतस्यैव वाचको भवति इत्यर्थः। व्याप्तिः एवं रूपेणैव वर्तते इति विद्यमानत्वात् तदेव समञ्जसम् इत्यर्थः। प्रणवविषयत्वमेव समञ्जसम्। कुत्र? छान्दोग्योपनिषदि। उद्गीतस्यापि तद्धदेव उद्गीतमाजह्रुः इति उद्गीतशब्दस्यापि प्रणवविषयत्वमेव समञ्जसम्। उपक्रम उपसंहार अविरोधादित्यर्थः इति। अन्यथा त्वं शब्दादिति चेन्नाविशेषात् न वा प्रकरणभेदात् परोपरीयस्त्वादिवत् संज्ञातश्चेत् तदुक्तमस्ति तु तदपि व्याप्तेश्च समञ्जसम् इति सूत्रचतुष्टयात्मकम् इदम् अन्यथात्वाधिकरणं सम्पूर्णम्। श्रीमते रामानुजाय नमः।